अचः परस्मिन् पूर्वविधौ आच इत्येतदादेश इत्यनेनान्येति अच आदेश इति परस्मिन् नीति सति सप्तमी तनस्य ततस्य परतिभिक्त इति लभ्यते तच्च आदेश विशेषण विधीयत इति विधि पूर्वस्य विधि पूर्व विधि तदाह परनिमित्तो जादेशः अस्थानीवत् स्यात् अस्थानी भूदा दचः पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये इति शुद्धयोपास्य इत्यदुदाहरणं तत्र हि शुद्धय उपास्य इति जाते प्रकृत सूत्रेण यकारस्य अस्थानीबद्भावेन अच् अच् परत्वेन अनचि च इति द्वितीयस्या प्राप्तो नोपदान्त इति दुर्वचने कर्तव्य अस्थानीबद्भाव निषेधो भवति इति अलश्चय विधावपि अस्थानादिवद् भावार्थमिदं सूत्रमिति न विस्मर्तव्यम् इति दिक्। अब है जो शुद्ध्युपास्य इत्यत्र अस्थानीबद्भाव कथं निरस्तः तो शुद्धि उपास्य इति स्थिते इको जनचि इत्वनेन स्थानत आंतर्जादिकारस्य जकारे कृते अनचि च इत्यनेन धकारस्य द्वितीयम् अत्र संकते ननु अस्थानीवदादेशो नलविधो इत्यनेन जकारस्य अस्थानीवद्भावेन अच्त्वमाश्रित्य अच् परत्वेन अनचि च इति द्वित्वं कथमिति चेन्न अनल विधो इति अस्थानीवद्भाव निषेधेन अच् परत्वाभावात् नो च अचः परस्मिन् पूर्वविधो इति अस्थानीवद्भावेन अच्त्वं स्यादिति वाच्यम् न पदान्तिति सूत्रेण दुर्वचने कर्तव्ये अस्थानीवद्भाव निषेधात्। अदर्शनं लोपः शब्द विषयक श्रवणमिह दर्शनम तस्याभावः अदर्शनम अस्थानेन्तरतमः इत्यतः अस्थानित्यनुवर्तते अस्थान प्रसंगः तथा च शास्त्रतः शब्दस्य कस्यचित् श्रवण प्रसंगे सति सदश्रवणं तत्लोप संज्ञं भवति इत्यर्थः तदाह मूले प्रसक्तस्या दर्शन लोप संज्ञं स्यादिति सुदधय उपास्येति स्थिते संयोगान्त लोपं संकितुं लोप संज्ञा सूत्रमिदं विवक्षितम् इति दिक्। प्रश्न है जो हलो जमां जमी लोपः इति सूत्रस्य प्रयोजनं किम्? अयं भावः हर्जनुभवः न हस्यति इत्यादो अचोरः भ्यां द्वे इत्यनेन द्वितीये द्वियकारकं तद्भावे एक यकारकं रूपं सिद्ध्यति
इति इति हलो जमांग जमी लोप इत्यस्य प्रयोजनम किमति चेन्न अति आदिते रादित्यस्य वा अपत्यम आदित्य इत्यत्र विभास्या जलोप विधानार्थं तस्यावश्यकत्वात् तथा आदित्य शब्दाद देवतार्थे दित्य दित्यादित्य परत्युत्तर पदान्यः इति ण्यो प्रत्यय भवत्वात् जस्येति च इत्यकार लोपे हलो जमां जमी लोप इति विभास्या जलोपे उक्तं रूपं सिद्धं भवति इति दिक्। उपसर्गाधृत धातो इति सूत्रस्य व्याख्या कुर्यात्। ननु क्रियाजोगे सत्येव उपसर्ग संज्ञा विधानेन उपसर्ग ग्रहणादेव धातो इति लाभे सूत्रे धातो इति व्यर्थमिति चेन्न प्ररिच्छति इत्यवस्थायाम रीत्यकः इति प्रकृति भाव वारणाय धातो इति जोग विभागस्यावश्यकत्वात् तथा ही उपसर्गादृति इति धातो इति च सूत्रं विभज्यते तत्र पूर्व सूत्रे धातो इत्यर्थात् लभ्यमादाय उक्तार्थ लाभः धातो इति उत्तर सूत्रेपि उपसर्गादृति इति पूर्व सूत्रमनुवर्तते ततश्च परोपि ऋत्यकः इति प्रकृति भाव पुनर्वृद्धि विधान सामर्थ्यान्नो भवति इति दिक्। अंतादिवच्च अत्र एकः पूर्वपर्यो इति सूत्रमनुवर्तते यथा शंख परिभाषाया अंतादिवच्च इत्यस्य क्रमेण अन्वयः ततश्च पूर्वपर्योर्भवन् एकः आदेशः पूर्वस्य अंतवत् अपरस्य आदिवत् स्यात् इत्यर्थो लभ्यते। पूर्वस्यान्तवत् इत्यस्योदाहरणं क्षीरपेण अत्र क्षीरप इन इति स्थिते आद्गुणः इत्येकादेशः एकारः तत्र पूर्वान्तवत्वेन पे इत्युत्तरपदस्य एकाच्छत्वात् एकाजुत्तरपदेन इति णत्वं भवति। परस्यादिवत् इत्यस्योदाहरणं खट्वा इति अत्र सवर्णदीर्घे कृते आकारस्य परादित्वेन दाप्यत्वात् ततः परस्य सोर्हलङ्यादि लोपो भवति इति दिक्। हरि एतो इत्यादावयमेवेति अयं भावः हरि ईशो इत्यादो प्लुत प्रगृह्जा अचिनित्यम इति
चक्री अत्र इत्यत्र इको सवर्णे साकल्यस्य ह्रस्वश्च इति च सावकाशम ततश्च हरि एतो इत्यादो परत्वात् इको सवर्णे इति ह्रस्व समुचित एव प्रकृति भावो भवेत् नित्य ग्रहणे तु तत्सामर्थ्येन प्लुतस्य प्रगृह्य संज्ञकस्य च अचि परेष्वमेव प्रकृति भावो नानिति बोध्यते तेन हरि एतो इत्यत्र द्विवचनान्तस्य इदुदे द्विवचनं प्रगृह्यम् इति प्रगृह्य संज्ञायामेव प्रकृति भावो भवति न तो इको सवर्णे इति ह्रस्व समुचित इति। क्या मिनट हो गए? 12 मिनट है भाई। 12 मिनट है भाई।